अस्तु मान्यः मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघः सेव्यतामक्षयो धीरः श्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मने। अस्माभिः गते पाठे यद्यत् पठितं तत् सकृत् स्मरामः। वयं तावत् अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र दिग्वर्गं पठन्तः स्मः। अस्य दिग्वर्गस्य अस्माकं क्रमे तत्र तृतीयः तृतीयः न द्वितीयः पाठः प्रवृत्तः। अस्मिन् पाठे दिग्भवस्य एकं नाम दिश्यं तु त्रिषु दिग्भवे इति पठितवन्तः। दिश्यं ततः दिक्स्वामिनां नामानि पठितानि। इन्द्रो वह्निः पितृपतिः नैऋतो वरुणो मरुत् कुबेर ईशः पतयः पूर्वादीनां दिशां क्रमात् इति। ततः इन्द्रादिगजानाम् एकम् एकं नाम अस्माभिः पठ्यमानम् अस्ति। कानिचन पठितानि च ऐरावतः पुण्डरीको वामनः कुमुदोऽञ्जनः इति। ऐरावतः पुण्डरीकः वामनः कुमुदः अञ्जनः इमानि पठितानि। पुष्पदन्तः इत्यादीनि पठनीयानि। पुष्पदन्तः सार्वभौमः सुप्रतीकश्च दिग्गजाः इति। तदनन्तरम् ऐरावतादीनां हस्तिन्यः अपि सन्ति। तासां विषये अपि द्रक्ष्यामः। करिण्यो भ्रमुः कपिला पिङ्गलानुपमाः क्रमात् ताम्रकर्णी शुभ्रदन्ती चाङ्गना चाञ्जनावती एवम्। आदौ तावत् पुष्पदन्तः इत्यादीनि यानि सन्ति एतानि अपि पठामः। मन्ये मम शब्दः सम्यक् श्रूयमाणः स्यात् भवद्भिः, अपि च फलकमपि दृश्यमानं स्यात्। हम्म, तर्हि पुष्पदन्तः इति अस्ति अग्रिमः। हम्म, हम्म, किं कथयति अस्मिन् विषये? कथयति पुष्पमेव दन्ताः यस्य। लेखनीं स्वीकरोमि। हम्म, लेखनी अत्र भवति खलु काचित् लेखनी अत्र। ओ परन्तु एतां लेखनीं यदि प्रयुञ्जे तर्हि चलति वा? चलति, पश्यामः। न न, परन्तु एतत् पश्चात् मार्जितं भवति। तामेव लेखनीं स्वीकरोमि। हा, पुष्पमेव दन्ताः यस्य, तादृशः अस्ति कश्चन पुष्पदन्तः। कः एषः? दिग्गजः, दिगीषाः गजाः। अस्तु। पुष्पदन्तस्तु दिङ्गाङ्ग दिङ्नागभेदे। दिङ्नाङ्ग न, दिङ्नागभेदे। विद्याधरान्तरे इति मेदिनी, मेदिनी कोशे एवं लिखितम् अस्ति। तस्य अन्यः अपि अन्ये अपि अर्थाः तत्र उक्ताः सन्ति। विद्याधरान्तरः इति कश्चन न ज्ञायते कः, द्रष्टव्यम्। एवं खलु। ततः अग्रिमं नाम अस्ति सार्वभौमः। सर्वस्यां भूमौ विदितः नाम ज्ञातः। तर्हि तत्र तत्र विदितः इत्यनेन सर्वभूमिशब्दात् अण्प्रत्ययः भवति। अनुशतिकादिनां चित्रेण उभयपदवृद्धिः भवति। नाम सर्व इत्यस्य सकारोत्तरवर्तिनः आकारस्य भूमि इत्यस्य भकारोत्तरवर्तिनः ऊकारस्य वृद्धिः जायते।
सार्वभौमी अ यस्य जनन इकारस्य लोपे सार्वभौम सार्वभौम इति रूपं तत्र सिद्धं भवति। सार्वभौमस्तु दिग्गजे चक्रवर्तिनी इति अस्ति। दिग्गजार्थे चक्रवर्ती यः भवति राजा तदर्थेपि भवति सार्वभौमशब्दः। सुप्रतीकः इति अस्ति अग्रे। तर्हि तत्र किं? महोदय, महोदय क्षम्यतां हा महोदय, पुष्प दन्त अत्र पुष्पम् इव दन्तः यस्य आम् इत्युक्ते अत्र उपमानवाची पूर्वपदसमासः अस्ति बहुव्रीहि। हा वक्तुं शक्यते। अत्र महोदय कश्चन उत्तरपदमपि अस्ति यस्य लोपं कृत्वा अत्र शब्दसिद्धः। न तथा नास्ति। शाकवार्थवादिना किमस्तत्? अत्र महोदय पुष्पम् इव दन्तः। नयोश्चर्थानां वाच्य वाच्य उत्तरपदलोपः इति तत्र अपुत्रः इत्यादीनि उदाहरणानि साध्यन्ते। तादृशं तु एका न। न महोदय, एका अन्या वार्तिका अपि अस्ति न महोदय, सप्तमी उपमानवाची सप्तमीमा उत्तरपदस्य। उष्ट्रमुखमिव मुखं यस्य सः उष्ट्रमुखः इति उच्यते खलु। अत्रापि महोदय न समानरीत्या तथा न भवितुम्। तथा किमर्थमपेक्षितं पुष्पदन्तमिव दन्तः यस्य तथा न भवति खलु। पुष्पस्य दन्ताः भवन्ति वा न भवन्ति। उष्ट्रमुखमिव मुखं यस्य सः उष्ट्रमुखः यद् वार्तिकं भवता उक्तं तद्वदत्र कुर्मः चेत् सम्यक् न भवति। पुष्पदन्तमिव दन्तं यस्य कथं पुष्पाणां दन्ताः भवन्ति वा न भवन्ति। ततः न युज्यते महोदय। अस्तु। सम्यक्। अस्तु महोदय। ततः सार्वभौमस्तु दिग्गजे चक्रवर्तिनी एतत् जातं खलु। एतत् कुत्र उच्यते हैमकोशे। अग्रे किमस्ति सुप्रतीकः इति। शोभनाः प्रतीकाः नाम अवयवाः यस्य सः सुप्रतीकः भवति। अत्रापि बहुव्रीहि। सुप्रतीको दिगीषे दिगीषेभे दिगीष इभे हा इभः भवति गजः। दिगीषः यः गजः इभः तस्मिन् अर्थे सुप्रतीकशब्दः प्रयुज्यते। शोभनावयवे त्रिषु इति शोभनावयवार्थे लिङ्गत्रयेपि भवति इति भावः। दिग्गजाः एते सन्ति दिषु विख्याताः गजाः दिक्षु विख्याताः गजाः। हम्म, अतः दिग्विख्याताः गजाः अत्र उत्तरपदलोपः वक्तुं शक्यते। शाकभारथिवादिनाम् उत्तरपदलोपस्य उपसङ्ख्यानम् दिगीषाः गजाः इत्येव अत्रापि उत्तरपदलोपः वक्तव्यः। तदेव पश्यन्तु अत्र शाकपार्थिवादिनाम् उत्तरपदलोपस्य उपसङ्ख्यानं शाकप्रियः पार्थिवः शाकपार्थिवः इति यथा तद्वत् अत्रापि उत्तरपदलोपि तत्पुरुषः गन्तव्यः। इन्द्रादिगजानाम् एकैकम् इन्द्रादयः ये गजाः तेषाम् एकैकं नाम अत्र अस्माभिः पठितम्। मन्ये विषयः स्पष्टः स्यात्। समीचीनम्। तेषां हस्तिन्यः अपि सन्ति अर्थात् दिग्गजानां स्त्रियः अपि सन्ति। तर्हि तत्र श्लोकः अस्ति करिण्यो करिण्यो नाम तद् हस्तिन्यः इति भावः। करी गजस्य कृते करी इति अपि वदन्ति खलु हस्ती करी स्त्रीलिङ्गे करी करिणी करिण्यः बहुवचनं। करिण्योऽभ्रमु कपिला पिङ्गलानुपमाः क्रमात् इति एवं खलु। तत्र हम्म अष्टौ दिग्गजाः खलु तेषां क्रमशः इमाः स्त्रियः सन्ति। ताम्रकर्णी शुभ्रदन्ती चाङ्गना चाञ्जनावती प्रथमा अत्र अस्ति अभ्रमुः
प्रथमस्य गजस्य स्त्री अभ्रमुः, द्वितीयस्य गजस्य स्त्री कपिला, तृतीयस्य गजस्य स्त्री पिङ्गला, चतुर्थस्य गजस्य स्त्री अनुपमा, पञ्चमस्य गजस्य स्त्री ताम्रकर्णी, षष्ठस्य गजस्य स्त्री शुभ्रदन्ती, अष्टमस्य गजस्य स्त्री न सप्तमस्य गजस्य स्त्री अङ्गना, अङ्गना, अ, अष्टमस्य गजस्य स्त्री अञ्जनावती। एतेषु बहवः शब्दाः भिन्नार्थेषु प्रयुज्यन्ते, परन्तु प्रकृते गजानां स्त्रीणां कृते पत्नीनां कृते उच्यमानं वर्तते। एकां पङ्क्तिम् अत्र पठामः, करिण्यो भ्रमो इत्यादि। महोदय नमस्कारः महोदय। नमो नमः महोदय। एते गजाः तत्र देवताः गजाः सन्ति वा? इति वक्तुं शक्यते। दिग्गजः इति उक्तम्। हाँ, अस्तु। अम्, अस्तु अस्तु। एवं पुराणानुसारेण। अत्र उपरि अपि उक्तं महोदय, दिग् ईशा गजा इति वा, इत्युक्ते दिगस्य ईश एव। स्वामिनः दिक्षु विख्याताः वा दिग्विख्याताः वा। अभ्र अभ्र एकक्षरम्। अभ्रः आकाशः, न अभ्र आकाशः एव माति, तर्हि तु हा हा एकक्षरम्। अभ्रः आकाशः एव माति, पश्यामः। मामाने इति धातोः मित्रयुवादित्वात्, मित्रयुवादिभ्यः इति कश्चन गणः तत्र उणादिषु मित्रयुः इत्यादयः शब्दाः तत्र सिद्ध्यन्ति। इति कुः, एवं खलु, अत्र पूर्णविरामः कुः अनन्तरं। तर्हि कुः कु इत्यस्य उ अवशिष्यते। अभ्रोपपदे अभ्रः अभ्रः नाम आकाशः एव माति वा, परन्तु तर्हि तु द्वितीयान्ततया पाठः न भवेत् वा। अभ्रम् आकाशं माति, मा मानेति सकर्मकः खलु पाठः, सकर्मकः खलु धातुः, तर्हि द्वितीयान्तता स्यात् इति चिन्तयामि। परन्तु प्रथमान्ततया स्वीकृतं चेत् तर्हि तु अभ्रः आकाशः वा कर्ता अस्ति अत्र, सः एव माति इति। तर्हि आकाशः माति यां सा, एवं तर्हि अत्र अर्थः आगच्छन्नस्ति। यां हस्तिनीं सा माने, तर्हि अभ्र उपपदे मा धातोः कुप्रत्ययः, तस्य उ अवशिष्यते आतो लोपि इति च इत्यनेन आकारस्य लोपः। अभ्रम उ अभ्रमु धेनुशब्दवत् रूपाणि अत्र अवगन्तव्यानि। अन्यापि व्युत्पत्तिः काचित् उक्ता, न भ्राम्यति, तर्हि नै उपपदे भ्रमु धातोः भ्रूतृचर् इत्यादि सूत्रद्वारा उप्रत्ययः, तर्हि न भ्रम उ न लोपो नयः अभ्रम उ अभ्रम इति एवं रूपम् अत्र भवति इति अवगन्तव्यम्। कोऽर्थः मन्थर गामिनीत्यर्थः इति वा। मन्थर नाम मन्दं, कुत्र गतम् उपरि गच्छ। मन्थं मन्थरशब्दस्य भवति मन्दं, गामिनी गमनं करोति या सा इति भावः। सम्यक्। अग्रे कपिला इति नाम अस्ति खलु। वर्णत्वात् कपिला पिङ्गले, पिङ्गले कुतः आगतम्। कपिला पिङ्गला नामद्वयमस्ति, तर्हि तदेव। कस्मिन् श्लोके स्मः महोदय? वयं पञ्चमे श्लोके स्मः। पञ्चमे। पञ्चमे न, चतुर्थे, चतुर्थस्य उत्तरार्धम्।
द्वितीयपङ्क्तिः पठ्यमाना तर्हि कपिलपिङ्गलवर्ण वर्णत्वात् कपिला पिङ्गलेन कपिलवर्णः अस्याः अस्ति इति कपिला पिङ्गलवर्णः अस्याः अस्ति इति पिङ्गला अर्षादिभ्यो चित्तेन मतुवर्थे अच प्रत्ययः वक्तव्यः इति भावः कपिला रेणुकायाञ्च शीर्षपा गोविशेषयोः पुण्डरीककरिण्यां स्त्रीवर्णभेदे त्रिलिङ्गकम् नानरे वासुदेवे च मुनिभेदे च कुक्कुरे इति मेदिनीकोशे एवम् अस्य अन्येऽपि अर्थाः उक्ताः सन्ति रेणुका परशुरामस्य माता हम्म, हिमाचले प्रसिद्धं स्थानमस्ति रेणुका इति नगरस्य नामेव रेणुकाजी इति अस्ति अ, सिर्मौर् जनपदे यत्र परशुरामस्य मातुः नाम्ना एकः सरोवरः अपि अस्ति रेणुका लेक् इति शिंशपा वृक्षस्य नाम अस्ति गोविशेषः पुण्डरीककमलं करिणी तदेव गजा हस्तिनी स्त्रीलिङ्गे भवति वर्णभेदे तु लिङ्गत्रयेपि भवति कपिला इति वर्णविशेषः अपि अस्ति तद् विशेष्यानुसारं भवति वर्ण नानले वासुदेवे न अनले वासुदेवे च मुनिः अथवा नानलशब्दः पृथगेव अस्ति वा इत्यपि द्रष्टव्यं न अनल इत्यपि भवति परन्तु कदाचित् नानल इति पृथक् शब्दः नास्ति खलु एकवारं पश्यामः नानल न इति द्रष्टव्यम् एवं मेदिनीकोशे अस्ति अग्रेपि अस्ति किमपि मेदिनीकोशस्य इतोपि श्लोकाः सन्ति पिङ्गलविषये कथयति पिङ्गलः नागभिद् रुद्र नागभिद् नागं भिनत्ति इति नागभित् रुद्रचण्डांशु पारिपार्श्वके निधिभेदे कपौ अग्नौ पुंसि स्यात् कपिले अन्यवत् स्यात् कपिले अन्यवत् कपिले नाम अन्यवत् नाम विशेष्यवत् इति अभिप्रायः स्यात् वा स्त्रियां वेश्याविशेषे च कः शब्दः पिङ्गलः करिण्यां कुमुदस्य च एवं मेदिनीकोशे अस्ति नाडीभेदे कर्णिकायाम् इत्यपि पाठः दृश्यते न एते अन्येपि अर्थाः सन्ति तद् यथा यथं द्रष्टव्यः अस्माकं तु मुख्यार्थः अत्र कः चलति हस्तिनीनां विषये महोदय क्षम्यतां महोदय अत्र कपिला इति शब्दे वर्णभेदे त्रिलिङ्गिकम् इत्यस्य को अर्थः? हाँ वर्ण कलर रंग दे इत्युक्ते रंग इत्युक्ते कपिल कपिला कपिलम् एवं आम प्रयोग। आम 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 एषः पटः कपिलः एषा शाटिका कपिला एतद्युतकं कपिलम् अवगतम् अवगतम्। हम्म, अत्र पुनः नानले वासुदेवे मुनिभेदे कुक्कुरे अत्र पुल्लिङ्गे प्रयोगः अस्ति। स्यात् तद् क्रमेण यदि मेदिनीकोशं पश्यामः तदा ज्ञायते अस्ति। वस्तु शब्दानाम् एतान् शब्दान् दृष्ट्वा तु इत्थमेव ज्ञायते यत् पुल्लिङ्गे एव भवति कुक्कुरं न भवति कदापि वासुदेवं न भवति कदापि नपुंसकलिङ्गे आ, अनुपमा हाँ, क्रमः महोदय एक महोदय पुनः अत्र महोदय पिङ्गलो प्रथमं शब्दो सम्यक् नागभित् द्वितीयं द्वितीय शब्द कः? रुद्रः रुद्रचण्डांशु। रुद्रः चण्डांशु अंशु नाम सूर्यः अस्तु एवमस्ति अस्तु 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 धन्यवादः। अनुपमा अनुपमा अपि काचित् अस्ति गजिनी हस्तिनी श्रेष्ठत्वात् नास्ति उपमा अस्याः सम्यक्
अविद्यमाना उपमा यस्याः सा अनुपमा तदेव नयोस्त्यर्थानां वाच्यवाचोदरपदलोपः इत्यनेन तत्र बहुव्रीहि अवगन्तव्यः। अनुपमस्तु भवेदयम् उपमारहितेनु उपमारहिते अनुपमेभ्याम् हा, कीदृशं पदमस्ति। एतद् मे कस्य कोशस्य न ज्ञायते। अनुपमस्तु भवेत् अयम्। अनुपमशब्दः तु पुल्लिङ्गे। उपमारहिते अनुपमे अनुपमेभ्यां वट् इस् दिस् अनुपमे अनुपमे एकारान्तः शब्दः न स्यात् खलु। अनुपमेभ्यां भ्याम् इति तु प्रत्ययः एव भासते। एतद् द्रष्टव्यम्। उपमारहिते अनुपमे अग्रे आभ्याम् इति वा? आभ्यां चेत् अभि पूर्वरूपं तु न स्यात्। उपमे न तथापि न सम्भवति। अभ्या अभ्या कोऽपि शब्दः भवति वा? न भवति खलु। अभ्यागतः अभ्या न ज्ञायते भवन्तः पश्यन्तु कदाचित्। अनुपमेभ्यां न न अत्र पादटिप्पणी काचित् अस्ति मम अत्र अपर पुस्तके अनुपमेभ्याम् इत्यत्र पादटिप्पणीं पश्यन्नस्मि। तत्र लिखितं कोष्ठस्थः पाठः निर्णयसागरीयः। निर्णयसागरग्रन्थे एषः पाठः कुत्रचित् अस्ति न। टीकाकारः यथा पाठं प्राप्तवान् तथा लिखितवान् परन्तु पदे तु मम सन्देहः अस्ति। भवतु अग्रे गच्छामि। यद्यपि एकारान्तः शब्दाः भवन्ति तथापि न ज्ञायते किं स्वारस्यम्। हा, तर्हि अवशिष्टान् अपि पश्यामः शब्दान् शुभ्रदन्ति इत्यादीनपि किञ्चिदेव अस्ति पश्यामः तर्हि। ताम्रौ कर्णौ यस्याः ताम्रवर्णीयौ ताम्रकर्ण पाककर्ण इत्यादिना ङीष् पाककर्ण इत्यादि सूत्रद्वारा ङीष् भवति। पाककर्णी नासिकोदरौ नासिकोदर इत्यादि सूत्रद्वारा वा ङीष सम्भवति। पाककर्म पाककर्णे इत्युक्ते किम् अस्ति न न महोदय? तत् सूत्रमस्ति महोदय। सूत्रमस्ति वा? हा, अस्तु। तत्तु सूत्रमस्ति। तस्मिन् सूत्रे तत्र करणशब्दः आगतः खलु। ताम्रकर्णे इति अस्ति। हम्म तत्र पाककरणपर्णपुष्पफलमूलबालोत्तरपदा च इति अस्ति। अपि च नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च स्त्रीप्रत्ययप्रकरणस्य सूत्रद्वयमिदं वर्तते। शुभ्रदन्ति शुभ्रौ दन्तौ यस्य अथवा अस्याः सा शुभ्रदन्ती अस्ति। अत्रापि नासिकोदरौष्ठजङ्घादन्तकर्णशृङ्गाच्च इति सूत्रेण ङीष् भवति शुभ्रदन्ती। तत्र मेदिनीकोशे किमुक्तं शुभ्रदन्ती सुदन्त्यां स्यात् पुष्पदन्ते भयोषिति इभयोषिति इभस्य योषित् इभयोषित् नाम गजस्य पत्नी। शुभ्रदन्ती इति वा पाठः शुभदन्ती इति वा पाठः तदा चेत् शुभौ दन्तौ अस्याः एवं वा तत्र अवगन्तव्यम्। अङ्गना अगिगतौ इदित् धातुः अस्ति। इदितो नुम् धातोः अङ्ग युच् अङ्ग यु ततः टाप् अङ्गना इति जायते। यु स्थाने अनादेशः योरनाको कल्याणानि अङ्गनानि अस्याः इति वा। कल्याणानि नाम मङ्गलकारकाणि अङ्गानि अस्याः।
अङ्गात् कल्याणे इति नः अङ्गशब्दात् कल्याणार्थे गणसूत्रेण न प्रत्ययः भवति इति भावः एवमपि सिद्ध्यति अङ्गनाशब्दः अञ्जना अञ्जनावती एवमस्ति खलु अञ्जनवर्णत्वात् अञ्जनम् अस्ति अस्याः अञ्जनम् अस्ति अस्याः मतौ बह्वचः सूक्तसाम्नोः एकक्षणम् मतौ न न मतौ बह्वचो नजिरादीनाम् एतेन अञ्जनशब्दात् मतुप् इति प्रत्ययं कुर्मः खलु मतुपः मत् इति अवशिष्यते तदा मतौ बह्वचो नजिरादिनाम् इत्यनेन सूत्रेण अञ्जन इत्यत्र नकारोत्तरप्रतिनः अकारस्य दीर्घः भवति अञ्जना इति जायते अञ्जना मत् मतोर्वयवादिभ्यः इत्यनेन मादुपधायाश्च मतोर्वयवादिभ्यः इत्यनेन मकारस्य वकारः भवति अञ्जनावत् ततः ङीप् इति कृत्वा अञ्जनावती इति रूपं सिद्धं भवति क्रमेण ऐरावतादीनां हस्तिनीनाम् एकैकं रूपम् एतद् भवति ऐरावतः ऐरावतादयः ये गजाः अष्टौ परिगणिताः तेषाम् एकैकमिदं रूपं भवति इति भावः तर्हि पश्यन्तु गजानां गज पत्न्यः अपि अस्माभिः ज्ञाताः इदानीम् अग्रे अस्ति यः विषयः तम् अग्रिमे पाठे पठिष्यामः अधुना मास्तु हम्म। महोदय क्षम्यतां महोदय पिङ्गला इति शब्दे यत्र अत्र द्वितीया पङ्क्ति अस्ति महोदय तत्र नाग भिक् रुद्रचण्डाशु पारिपार्श्वके निधि भेदे कपाव अग्नो पुंसि स्यात् इत्युक्ते एते सर्वे शब्दाः पुल्लिङ्गे निधिभेदे कपौ अग्नौ च पुंसि आम् पुंसि इत्युक्ते नाग भिद् इति आरम्भात् इति भाति इति भाति अग्रे महोदय कपिले अन्यवत् इत्युक्ते किम् नाम अत्र त्रिषु लिङ्गेषु यथा कपिल इति चिन्तयामि नाम कपिले अन्यवत् अन्यवत् न अन्यः कः तर्हि विशेष्यः इति भाति विशेष्यवत् कपिलार्थे तस्य लिङ्गं भवति इति वर्णः विवक्षितः वा कः विवक्षितः द्रष्टव्यं सः कोशः एव अत्र इतोपि अनुसन्धेयः अस्तु अग्रे अपि महोदय स्त्रियां वेश्यविशेष्ये करिण्यां कुमुदस्य नाडीभेदे कर्णिकाम् इत्युक्ते एते सर्वे शब्द आम् स्त्रीलिङ्गे आम् अस्तु अस्तु धन्यवादः एवमस्ति मान्यः तर्हि उत्तमम् अग्रिमे सप्ताहे पुनः मिलामः धन्यवादः मङ्गलं कुर्मः यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सर्श्रिये चामृताय च एवञ्च अमरकोशस्य दिग्वर्गस्य एषः तृतीयः पाठः अस्माकं क्रमे सम्पन्नः अग्रिमपाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः नमः सर्वेभ्यः शुभदिनं सारोग्यं भवतु सर्वेषां नमो नमः